अथ श्री पृथ्वी ब्रह्मांड यात्रा महास्त्रोत्रम समय मार्ग यात्रा प्रथमः अध्यायः मंगलाचरणम्। श्री गणेशं नमस्यामि विघ्नराज दयानिधिं यत्प्रसादात् प्रवक्ष्यामि पृथिवीं यात्रां सनातनीम्। सरस्वतीं नमस्यामि ज्ञान विज्ञानदायिनीं यस्याः प्रसादतो वाणी सत्यपन्थानमाश्रिता। नमोऽस्तु सूर्यदेवाय विश्वतेजो निधायते यस्य भाषा समुत्पन्नं जीवनं चराचरम्। नमोऽस्तु पृथ्वी मात्रे विश्वधात्रे नमो नमः। जन्मदात्रे जीवनदात्रे मोक्षदात्रे नमो नमः। अन्नदात्रे जलदात्रे प्राणदात्रे नमो नमः। विश्वमातरि वन्दे त्वां सर्वभूतहितैषिणीं। द्वितीयः अध्यायः आदिसृष्टिः। कल्पारंभे रवेर्मध्ये महानासीद्विकम्पनः धूलिधात्वग्निसंगातः समुत्पन्नो महाबलः। व्योममार्गे विनिष्क्रान्ता धूलिरग्निसमन्विता कोटियोजने दूरस्थं मार्गम् अग्ने समास्थिता। कणे कणे रूपाचीय पिंडमारूपमवापसा धारयन्ते महाशक्तिं पृथिवी भावमुपागता। जीवनस्य भविष्यार्थं बीजान्त्यन्तर्वेशयते महायात्रां मथारब्धः कालचक्रानुसारिणीम्। अंतस्तेजो बहिशैत्यं धारयन्ति धृतव्रता दीर्घमार्गं समारुह्य शनिर्वृद्धिमुपागताः। ब्रह्माण्डयात्रायाः प्रारम्भः। दीर्घकालेन सा देवी व्योममार्गमनोव्रता महाशान्त्यं समालभ्य स्वदेहं समवर्धयते शैलधातून् समादाय स्वरूपं समपूरयते। दृढत्वं गौरवं चैव क्रमशो अभ्यधिको भवते। जीवबीजानि सर्वाणि स्वगर्भे परिरक्षति भविष्यस्य हितार्थाय धैर्येण समतिष्ठत। शीतदेशान्नतिक्रम्य दीर्घमार्गमनोव्रता कालस्य महतीं गाथां मौनभावेन चाकरोत्। कोटिमार्गान्नतिक्रम्य क्रमशो वृद्धिमागताम्। विश्वमाता महाशक्तिः स्थैर्यमेव समाश्रिता। तृतीयः अध्यायः शनिग्रहमार्गे महायात्रा। शनिमार्गे मुपागम्य दीर्घकालं व्यवस्थिताम् सूर्यस्य परितो नित्यं यात्रां चक्रे धृतव्रता। 29 शब्दानां परिक्रम्य पुनः पुनः महायुगं समप्याथ धैर्यमार्गमुपेयिवान्। स्वदेहे धातुं संचारं क्रमशो अभिवर्धयते। अंतर्गर्भे महाशक्तिं नित्युक्तां न्यवेशयते। जीवबीजानि रक्षन्ते विश्वमाता दयानिधिः। लोकानां भवितव्यस्य नित्यं चिन्तामकारयते। शनियात्रां समाप्तौ सा बृहस्पति पथं ययो नववृद्धे समारभ्यं धारयन्ति धृतव्रता। चतुर्थः अध्यायः बृहस्पति ग्रह मार्गे महायात्रा।
बृहस्पतिर्महामार्गे धरा धैर्यमुपागता दीर्घकालं समस्थाय सूर्यं नित्यं प्रदक्षिणमे द्वादशाब्दे परिक्रान्त्यं पुनः पुनरकारयते महायुगं व्यतीत्याथ स्वरूपं समवर्धयते धातूनां विविधा शक्तिः स्वदेहे समधारयते स्थैर्यं बले मथो तेजः क्रमशो अभिविवर्धत गर्भे निहिते बीजानां रक्षणे निरता सदा भविष्य जीवलोकस्य माता चिन्तामकारयते बृहस्पतेः पथं त्यक्त्वा मङ्गलस्य पदं ययो नूतनस्य विकासस्य सोपानमिव चिन्तयत् पंचमः अध्यायः मंगलग्रहमार्गे महायात्रा मंगलस्य महापन्था प्राप्य धात्री धृतव्रता शीतोष्णयोः समायोगं स्वदेहे समकल्पयते तापशैत्यं समायोगादे देहात् सुदृढतां गतः अंतर्गर्भे महाशक्तिः क्रमशो अभिव्यवर्धत शैलधातून् समादाय नवमङ्गं व्यकल्पयते जीवनस्योपयोगाय सर्वसिद्ध्यं समाहरते दीर्घकालं समासाद्य मंगले परिवर्तिनी महायुगं समप्याथ पृथ्वी मार्गमुपागमते पृथ्वी लोकं समासाद्य नूतनं पर्वमादधे जीवनस्य विकासाय स्वदेहं समकल्पयते षष्ठः अध्यायः पृथ्वीलोकस्य स्थानं पृथ्वीलोकस्य महालीला पृथ्वीलोके मुपागम्य धरास्थैर्यमवाप सा दीर्घयात्रां फलं दिव्यं स्वरूपे समदर्शयते धातुभिः पर्वतैश्चैव स्वदेहं समलङ्कृतं दृढमूलं महाकायं क्रमशो अभ्यकरोद्धरा अंतर्गर्भे महातेजो बहिर्भूमिर्व्यवस्थिताः शक्तिसन्तुलनं कृत्वा धरां सौन्दर्यमावहते बाष्पराशे समुत्सृज्य मेघमालामकल्पयते वृष्टिधाराभिरनिशं भूमिस्निग्धामकारयते सलिलानि समुत्पन्ना सरितः सागरस्तथा जीवनस्य निवासार्थं भूमिरेतान्मकल्पयते उन्नतान् गिरिशृङ्गाश्च निम्नदेशान् तथा करोते नद्यः स्वैरं प्रवहन्त्य भूमिशोभामवर्धयन् वनभूमिरे विकस्वरा भूते बीजानां प्रसवायवे भूमिरे हरिते वर्णाभा शोभते सममनोहरा औषध्यः फलवन्तश्च वृक्षाः पुष्पसमन्विताः प्राणिनां हितकामार्थं धात्र्यां समविवर्धिताः वायुमण्डले माधाय प्राणधारां व्यकल्पयते जीवनस्य प्रवृद्ध्यर्थं सन्तुल्यं समधारयते एवं सिद्धे महिदेहे जीवनस्य दयो भवते धरामता महाप्रीता नूतनं पर्वमाविशते सप्तमः अध्यायः सिद्धजीवनस्य प्रथमे प्रादुर्भावः सिद्धायां धरणो तस्य जीवनस्याभवत् क्रमः सूक्ष्मबीजं समुत्पन्नं मातुर्गर्भे व्यवस्थितम्
आपः शान्तां प्रवृद्धाश्च तेजो वायुः समन्विता तत्र जीवने बीजानां संस्कारः समजायत सूक्ष्मरूपाणि भूतानि सलिलेषु प्रजगिरे कालयोगेन ते सर्वे वृद्धिमार्गमुपाययुः जीवनं विविधाकारं क्रमशो अभिव्यजायत धात्रे तानि समालोक्य हृष्टचित्ता व्यराजत वनस्पतिः समुत्पन्नाः हरितच्छायधारिणः भूमेः शोभां विवर्धन्तः प्राणिनां हितकारिणः महावृक्षा महागुल्मः लताः पुष्पा फलान्विता धरण्याः काञ्चनं भूषां स्वयमेव प्रचक्रिरे प्राणवायुः समुत्पन्नः जीवनस्योपकारकः सर्वभूतैः हितार्थाय धात्र्यां समुपकल्पितः पश्चात् कीटाः पतंगाश्च जलजाश्च प्रजगिरे नानारूपेण धरा जीवाः क्रमेणाभिवर्धिरे खेचराः स्थलचाराश्च वनचाराश्च जन्तवः स्वस्वभावं समासाद्य धरणीं समलङ्कृताः जीवलोकः समृद्धो भूते नानारूप समन्वितः धरामातां प्रहृष्टासने मानवार्थमचिन्तयते अष्टमः अध्यायः मानवदेहस्य सिद्धिः क्रमवृद्धो प्रजाः सर्वाः नानादेह समन्विताः श्रेष्ठरूपस्य सिद्ध्यर्थं धरा चिन्तामुपाददे बहून् देहान् समुत्पाद्य जीवान् संस्कारयद्धरा अनुभवे शनेरेव विवेकं समवर्धयते बलं बुद्धिं च मेधां च क्रमशोऽभ्यवर्धयते योग्यं देहं समालोक्य धात्रेः तुष्टिमुपागता हस्तपादौ सुदृढो कृत्वा वाचं बुद्धिं च निर्ममे कर्मयोगे समर्थं तं देहमग्ने न्यवेशयेते मानुषं तनुमासाद्य जीवो ज्ञानमवापहि विवेकदीपे सम्पन्नः धर्ममार्गे मनोस्मरन् भाषाशक्तिं समादाय चिन्ताशक्तिं च मानवः पृष्ठा ज्ञातुं समारब्धः विश्वस्यापि रहस्यकम् अग्निं ज्ञात्वा ततः पश्चात् वासगृहिण्यात् कल्पयते समाजं सममस्थाप्य सहजीवनमाचरते कृषिविद्यां समासाद्य धान्यबीजान्यरोपयते मातुरन्नं समादाय जीवनं समपोषयते ग्रामान् पश्चान्नगरण्यथ सेतुमार्गान् कल्पयते कौशलेर्विविधैर्नित्यं लोकजीवनमर्धयते मानवे विकसिते सम्यक् धरा हृष्टा दयानिधि ज्ञान विज्ञाने वृद्ध्यर्थं नूतनं पर्व चिन्तयते